अथ रुद्रयामलयोक्तश्रीशिवसहस्रनामस्तोत्रम्। ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्धकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ॐ अस्य श्रीशिवसहस्रनामस्तोत्रमहामन्त्रस्य शम्भुर्ऋषिः, अनुष्टुप्छन्दः, सदाशिवो देवता, महेश्वर इति बीजम्, गौरी शक्तिः, सर्वैरिति कीलकम्, श्रीसाम्ब सदाशिवप्रीत्यर्थे जपे विनियोगः। ध्यानम् शान्तं पद्मासनस्थं शशिधरमकुटं पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशुमभयदं दक्षिणाङ्गे वहन्तम् नागं पाशं च घण्टां वरडमरुयुतं चाङ्कुशं वामभागे नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि। ॐ हिरण्यबाहुः सेनानीर्दिक्पतिस्तरुराडुरः हरिकेशः पशुपतिर्महान् सस्पिञ्जरो मृडः दिव्याधिर्बभ्रुषश्रेष्ठः परमात्मा सनातनः सर्वान्नराज्जगत्कर्ता पुष्टीशो नन्दिकेश्वरः आततायी महारुद्रः संसारास्त्रसुरेश्वरः उपवीतिरहन्तात्मा क्षेत्रेशो वननायकः रोहितस्थपतिः सूतो वाणिजो मन्त्रिरुन्नतः क्षेत्रेशो हुतभुग्देवो भुवन्तिर्वारिवस्कृतः उच्चैर्घोषो घोररूपः पत्तीशः पाशमोचकः ओषधीशः पञ्चवक्त्रः कृत्स्नवीतो भयो नघः सहमानः स्वर्णरेता निर्व्याधिर्निरुपप्लवः आव्याधिनीशः ककुभो निषङ्गीस्तेन रक्षकः मन्त्रात्मा तस्कराध्यक्षो वञ्चकः परिवञ्चकः अरण्येशः परिचरो निचेरुस्तायुरक्षकः प्रकृतीशो गिरिचरः कुलुञ्चेशो गुहेष्टदः भवः शर्वो नीलकण्ठः कपर्दी त्रिपुरान्तकः व्युक्तकेशो गिरिशयः सहस्राक्षः सहस्रपात् शिपिविष्टश्चन्द्रमौलिर्ह्रस्वो मीडुष्टमो नघः वामनो व्यापकः शूली वर्षीया न जडो ननुः ऊर्म्यः सूर्म्योऽग्रियः प्रथमः पावकाकृतिः आचारस्तारकस्तारो वस्वन्योऽनन्तविग्रहः द्विष्यस्रोतस्य ईशानो धुर्यो गव्यो मनोन्मनः पूर्वजो परजो ज्येष्ठः कनिष्ठो विश्वलोचनः अप्रगल्भ्यो मध्यमोर्म्यो जघन्यो बुध्नियः शुभः प्रतिसूर्योऽनन्तरूपः सोम्यो याम्यः सुराश्रयः। खल्यो वर्यो भयक्षेभ्यः श्लोक्यः पथ्यो नभोऽग्रणीः। वन्यो वसान्यः पूतात्मा श्रवः कक्ष्यः प्रतिश्रवः। आशुषेनो महासेनो महावीरो महा।